स्वरूपिणौ याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्वमीश्वरम् वन्दे बोधमयं नित्यं गुरु शङ्कररूपिणौ यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते सीताराम गुणग्राम पुण्यारण्यविहारिणौ वन्दे विशुद्धविज्ञानौ कवीश्वरः कपीश्वरौ उद्भव स्थिति संहारकारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं रामवल्लभां नतोऽहं रामवल्लभां नतोऽहं रामवल्लभाम् यन्मायावशवर्ति विश्वमखिलम् ब्रह्मादिदैवा सुरा यस्तत्त्वादिमृखैव भाति सकलम् रज्जो यथा हेर्भवः यत्पादपदमेकमेव हि भवाम्बोधिस्थितिर्षावताम् वन्देऽहमतमशेषकारणपरम् रामाख्यमीशं हरिं रामाख्यमीशं हरिं रामाख्यमीशं हरिं बस यावर रामचंद्र की जय बागेश्वर धाम